श्रीदेवीभागवतान्तर्गत मणिद्वीपवर्णन एकादशोध्याय अथ द्वादशोध्यायः श्लोकं, श्लोकं। तदुत्तरे महाशालाः पूर्वस्वमाद्विगुणाः स्मृताः अन्तरिक्षगतं त्वे तन्निराधारं विराजते सङ्कोचश्च विकासश्च जायतेऽस्य निरन्तरम् पटवत्कार्यवशतः प्रलये सज्जने तथा शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहम् प्रोक्तं यत्र देवी महोमयी ये ये उपासकाः सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च श्रीदेव्यास्ते च सर्वेऽपि त्यत्रैव भूमिप देवीक्षेत्रे ये त्यजन्ति प्राणान् देव्यर्चने रताः ते सर्वे यान्ति तत्रैव यत्र देवीमहोत्सवा घृतकुल्या दुग्धकुल्या दधिकुल्या मधुश्रवाः स्यन्दन्ति सरितः सर्वास्तथामृतवहाः पराः द्राक्षारसवहाः काश्चिज्जम्भूरसवहाः पराः आम्रेक्षुरसवाहिन्यो नद्यस्तास्तु सहस्रशः मनोरथफला वृक्षा व्याप्यः कूपास्तथैव च यथेष्टपानफलदा न न न्यूनं किञ्चिदस्ति न रोगफलितं वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यं कामक्रोधादिकं तथा सर्वे सस्त्रीका सहस्रादित्यवर्चसः भजन्ति सततं देवीं तत्र श्रीभुवनेश्वरीं केचित्सलोकतापन्नाः केचित्सामीप्यतां गताः सरूपतां गताः केचित्साष्ठितां च परे गताः या यास्तु देवतास्तत्र प्रतिब्रह्माण्डवर्तिनां समष्टयः स्थितास्तास्तु सेवं ते जगदीश्वरीं सप्तकोटिमहामन्त्रा उपासते महाविद्याश्च सकला स्वाम्यावस्तात्मिकां शिवां कारणब्रह्मरूपान्तां मायाशबलविग्रहाम् इत्थं राजन्मया प्रोक्तं मणिद्वीपं महत्तरं न सूर्यचन्द्रौ नो विद्युत्कोटयोऽग्निस्तथैव च एतस्य भासा कोट्यं स कोट्यं सेनापि ते समाः क्वचिद् विद्रुमसङ्कासं क्वचिन्मरकतच्छवी विद्युद्भानुसमच्छायं मध्यसूर्यसमं क्वचित् विद्युत्कोटिमहाधारा सारकां ति क्वचित् क्वचित् सिन्दूरनीलेन्द्र माणिक्यसदृशच्छवी हीरहारमहागर्भा दघद्धगितदिक्तटं काञ्च्यादावानलसमं तप्तकाञ्चनसन्निभं क्वचिच्चन्द्रोपलोद्गारं सूर्योद्गारं च कुत्रचित् रत्नशृङ्गिसमायुक्तं रत्नप्राकारगोपुरं रत्नपत्रैरत्नफलैर्वृक्षैश्च परिमण्डितम् नृत्यन्मयूरसङ्घैश्च कपोतरणितोज्ज्वलं कोकिलाकाकलीलापैः शुकलापैश्च शोभितं तन्मध्यभागविलसद्विकचत्रत्नपङ्कजैः सुगन्धिभिः समं तात्तु वासितं शतयोजनं चलद्रुमसमाकुलं चिन्तामणिसमूहानां ज्योतिषावितताम्बरं रत्नप्रभाभिरभितो धगद्धकितदितटं वृक्षव्रातमहागन्धवातव्रातसुपूरितं धूपधूपायितं राजन्मणिद्वीपायुतोज्ज्वलम् मणिजालकसच्चित्रतरलोदरकान्तिभिः तिङ्मोहजनकं चैतद् दर्पणोदरसंयुतम् फलश्रुति ऐश्वरस्य समग्रस्य शृङ्गारस्य अखिलस्य च सर्वज्ञतायास् सर्वायास्तेजपश्चाखिलन्यवै पराक्रमस्य सर्वस्य सर्वोत्तमगुणस्य च सकलायादयाश्च समाप्तिरिह भूपते राज्ञ आनन्दमारभ्य ब्रह्मलोकान्तभूमिषु आनन्दायै सर्वे तेत्रैवान्तर्भवन्ति इति ते वर्णितम् महत्तरं महादेव्याह महादेव्याः परं स्थानम् सर्वलोकोत्तमोत्तमम् एतस्य स्मरणात् सद्यः सर्वं पापं विनश्यति प्राणोत्क्रमणसन्धौ तु स्मृत्वा तत्रैव गच्छति अध्यायपञ्चकं त्वे तत् समाहितः भूतप्रेतपिशाचादिबाधा तत्र भवेन्नहि नवीनगृहनिर्माणे वास्तुयागे तथैव च पठितव्यं प्रयत्नेन कल्याणं तेन जायते इति श्रीदेवि भागवते महापुराणे अष्टादशां संहितायां द्वादशस्कन्धे द्वादशोऽध्यायः हरि हि श्रीगुरुभ्यो नमः हरिः